श्रीमद्वाल्मीकिरामायणं युद्धकाण्डं षण्णवतितमः सर्गः तथा तैः कृतगात्रैस्तु दशग्रीवेण मार्गणैः बभूव वसुधा तत्र प्रकीर्णा हरिभिस्तदा रावणप्राप्त सह्यं तं शरसम्पातमेकतः न शेखुसहितुं दीप्तं पतङ्गाज्वलनं तताम् तेर्दिता निशितै बाणैः क्रोशान्तो विप्रदु द्रुवुः पावकाञ्चिस्समाविष्टह्यमाना यथा गजाः प्लवङ्गानामनीकानि महाभ्रामहाभ्राणीव मारुतः संययौ समरे तस्मिन् विधमन् रावणा ್ರಾವಣ ಶರೈ ಕದನ ತರಸ ಕೃತ ರಾಕ್ಷಸೇಂದ್ರೋವನೌಕ ಸಾಂ ಆಸಸ त्वरितं राघवं रणे सुग्रीवस्तान् कपीन् दृष्ट्वा भग्नान् विद्राविदान् पितान् रणे गुल्मे सुपे निक्षिप्य चक्रे युद्दे द्रुतं य मन वीरं सतं निक्षिप्य वानरं सुग्रीवोऽभिमुखं शुद्ध क्षुत्र प्रतस्ते पाद पायुद पाश्वत पृष्ठत पृष्ठत सर्वे वनर युतपुर्मशलाश वनस्पती ननर्दयुधि सुग्रीव स्वरणे महता महा पोतयन विविधा शान्यान ममंतोत्तम राक्षसान ममर्दच महाकायो राक्षसान वानरेश्वर युगांत समये वायु प्रवृद्धान प्रवृद्धान गमानिव राक्षसानामनीकेशु शैलवर्षम ववर्षः अभ्यम आ यता मेघ पक्षि संगने कपीराज विमुक्तस्त शैलवर्षस्तु राक्षसा शिश पेतुर्ण इव पर्वता अथ संीयु राक्षसेशु समत सुग्रीवेण प्रभग्न न तत्सुच पतत्सुच निरूप विरूपाक्षस्वक नाम दन्वी विश्राव्य राक्षस रुत्य दुर्ग दुर्ग गर्षो गजस्कंद मुपारुह सतम द्विपम द्विपम विरूपाक्षो महाबल ननर्द भीम निर्गा वानरानभ्यदावत सुग्रीवे सशरान गोरान विससर्जम चमो मुखे स्थापयामास चोद्विग्नान राक्षसान संप्रहर्षयन सोति विद्धस शतेशितेर बाने ही कपिंद्रस्ते न रक्षसा चुक्रोशचमहाक्रोधो वधे चास्यमनो वधे मनो ददे ततः पादपयुद्ध पादपमुद्रित्य शूरः सम्प्रदनो हरे हरिः ततः पादपमुद्रित्य शूरः सम्प्रदनो हरिः अभिपत्य जगानास्य प्रमुखे तं महागजम् स तु प्रहाराभिहतस् सुग्रीवेण महागजः अपासर्पद् ધનુત્ર ધનુર્માત્રસાદનનાદ गजातु पति मतिता तूर्णम् अपक्रम्य स वीर्यवान् राक्षसोऽभिमुखः शत्रुं प्रत्युद्ग प्रत्युद्गम्य ततः आशभं चर्म च प्रगृह्य लघु विक्रम भत्सयन्निव सुग्रीवम् आससाद व्यवस्थितम् सहिन संग्रह्य प्रगृह्य विपुलां शिलां विरूपाक्षस्य चिक्षेप सुग्रीवो जलदोपमम् सतां शिलामापतन्तीं दृष्ट्वा राक्षसपुङ्गवः अपक्रम्य सुविक्रान्तः खड्गेन प्राहरत्तदा तेन खड्गप्रहारेण राक्षसा बलिनाहतः मुहूर्तमभवत् भूमौ विसंज्ञ इव वानरः सहसा स तदोत्पत्य राक्षसस्य महा महाहवे महावे महाहवे महा मुष्टिं संवत्य वेगेन पातयामास वक्षसि मुष्टि प्रहार भीहतो विरूपाक्षो निशाचर सुग्रीवस्य चमुमुके कवचं पातयास अभिहतो पत ससमुत्ताय पतितः कपिस्तस्य व्यसर्जय तल समानं सामनम हारम तद्रक्ष्रीवेण स मुद्यत नैपुण्या मोचयी मुष्टिनो रिताड़ ततस्तु संकृदरः सुग्रीवो वानरेश्वरः मोक्षितं चात्मनो दृष्ट्वा प्रहारं तेन रक्षसा ददर्शान्तरं तस्य विरूपाक्षस्य वानरः ततोऽन्यं पातयत् क्रोधात् छङ्गदेशे महातलं महेन्द्रा शनिकल्पेन पपात रुधिरक्लिन्नः शोणितम् समुद्धी, श्रोतो प्रस्रवणादिव विवृत्तनयनं क्रोधात् सफेन रुधिराप्लुतं ददृशुस्ते विरूपाक्षं विरूपाक्षतरं कृतं स्फुरन्तं परिवर्तन्तं पार्श्वेन नुदिरोक्षितम्

विनाशितं हरिपार्थिवेन बलं समेतं गङ्गाप्रतिमं बभूव इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये युद्धकाण्डे षण्णवतितमः सर्गः